हरि ओम नमः सूर्याय। इदानीं स्नातकोत्तर पाठ्यक्रमेस्मिन् भवतां समेषां स्वागतम् अत्र विधीयते। अद्य भवतां समक्षं चावत् ज्योतिषगणितस्य यत् त्रयोदश पत्रं वर्तते, पत्रेस्मिन् सिद्धान्ततत्त्वविवेकः नामक ग्रन्थः सुनिश्चितः वर्तते। ग्रंथेस्मिन् अद्यतनीयः पठनीयः पाठः वर्तते, सवर्तते चतुर्विंशः पाठः। तस्य नाम स्फुटबलन पूर्वकं बिम्बीय भुजा नयनम्, अर्थात् स्फुटबलनस्य संसाधनं कथं कर्तुं शक्यते, एवं च बिम्बीय भुजस्य भुजस्य संसाधनं कथं अस्माभिः कर्तुं शक्यते, एतादृशाः बहवः विषयाः अत्र सम्बद्धाः सन्ति। अयि भो मित्राणि, प्रत्येकस्यापि पाठस्य कानिचित् उद्देश्यानि भवन्ति। उद्देश्यम् अधिकृत्य यदि विचार्यते चेत् भवतां समक्षं प्रस्तूयते मया, पश्यन्तु तावत् कानि उद्देश्यानि अस्य पाठस्य सन्ति। तावत् प्रथमं यदुद्देश्यं वर्तते तद् वर्तते बिम्बीय आयन बलन साधने दक्षा भविष्यति, एवमेव बिम्बीय आक्ष बलनस्य ज्ञाने कुशलः भविष्यति, एवमेव बिम्बीय भुजस्य साधने नैपुण्यम् आगमिष्यति, तथा च स्पष्ट सरा नयने सक्षमा भविष्यति। यतो हि बिम्बीय भुज साधनम् आक्ष अयन बलन वशात् स्फुट बलनस्य संसाधने कथं कर्तुं शक्यते, केन प्रकारेण च नैपुण्यता आगच्छति, कुशलता वा आगच्छति, एवमत्र प्राप्यते। एवमेव स्पष्ट सरस्य आनयनमपि ग्रन्थेषु ग्रन्थेस्मिन् पत्रेस्मिन् वा प्रतिपादितं वर्तते। तद्वशात् स्फुट बलन संसाधने चतुरः भविष्यति, एवमेव भुजांश साधने पटुः भविष्यति। कमलाकर भट्टमते बिम्बीय भुज आनयनं प्रतिपादयितुं निपुणः भविष्यति, तथा च ग्रहलाघवी कथं भुजस्य संसाधनं प्रतिपादितं वर्तते, अस्मिन् तावत् कर्मणि समर्था भविष्यति, अर्थात् प्रतिपादयितुं समर्था भविष्यति। एतादृशानि बहूनि उद्देश्यानि सन्ति यैः तावत् येन अस्माभिः सम्यक्तया अस्य वर्णनं कर्तुं शक्यते, अस्य विचारो वा कर्तुं शक्यते। अयि भो मित्राणि, यदि अस्माभिः विचार्यते चेत् अस्मिन् पाठे आचार्य कमलाकरेण सिद्धांत तत्व विवेके स्पष्ट बलन संसाधनं स्पष्ट सर भुजयोः भुज प्रभृतीनां विषयाणां संसाधनं यत् प्रतिपादितं वर्तते, तस्य पाठस्य परिचयः तावत् कीदृशः वर्तते। यदि अस्माभिः विचार्यते रवि मध्याह्ने खस्वस्तिका जावद् अन्तरितु याम्युत्तरवृत्ते भवति तेन तांसः उत्तरा दक्षिणा वा भवन्ति, स्वनिरक्ष खस्वस्तिकयोरन्तरं सदा दक्षिण अक्षांशः निरक्ष स्वस्तिकाद् रवि पर्यन्त अपक्रमः तत्र भवति इति। एवमेव नतांस अक्षांशयोः तुल्यदिकत्वे वियोगेन भिन्न दिकत्वे सति योगेन नाडीक्रान्तवृत्तयोः अन्तरे जाम्योत्तरवृत्ते क्रान्त्यंशाः भवन्ति, ततः क्रान्तिज्ञाने सति तज्ज्यावशात् अर्कस्य आनयनोपपत्तिः तथा च नाडीक्रान्तवृत्तयोर्योगबिन्दौ क्रान्तिः शून्या भवति। यदि एतस्य विचारः क्रियते चेत् किं भवति, ततः त्रिभान्तरे तयोः वृत्तयोः परमान्तरमिता परमाक्रान्तिः, तत्र क्रान्तिमण्डलीयभुजज्या एवमेव त्रिज्यात्मिता भवति। अतो अनुपातः क्रियते क्रान्तिसंसाधने, यथा क्रान्तिसंसाधनम् अन्येषु ग्रन्थेषु प्रतिपादितं वर्तते तथैव अत्रापि प्राप्यते। यदि परं क्रान्तिज्यया त्रिज्या तुल्यभुजज्या प्राप्यते, तदा अभीष्टया मध्याह्नक्रान्तिनतज्यया का इति अनुपातेन रवेर्दौर्जाजा आगच्छति तत् भवतां समक्षं स्वयमेव दृश्यते। परमा क्रान्तिज्या तुल्य यदि त्रिज्या तुल्यभुजज्या प्राप्यते, तदा क्रान्तिज्यायां किमिति तच्चापं रवेर्भुजः,
सतु सायनः भवति यतो हि अत्र अत्र जा क्रांतेः गणना आचार्येण कृता वर्तते सा तु सायनमति नैव प्रतिपादिता। अथ यदि रविः मेषादि राशि त्रयगतो भवति तदा तस्य प्रथमपदे गतत्वात् गतचाप तुल्यमेव भुजमानम्, कर्क्यादौ द्वितीयपदत्वात् ऐस्य चापमेव भुजः इति भार्धाच्छोधनेन भुजः, तुलादौ तृतीये पदे गतचापमेव भुज इति भार्धयुक्ताद् एवं मकरादौ चतुर्थ पदे ऐस्य चापस्य भुजत्वात् तत्र किं भवति द्वादश परिमितात् शोधितात् लब्ध चापाद् रवेः भुजो भवति। एवं समागते सायने रविभुजे अयनांशस्य विशोधनेन निरयणो मेषादिको वास्तवो रविर्भवति इति सिद्धं, यथा सूर्य सिद्धान्ते प्रतिपादितं वर्तते। पश्यन्तु स्वक्षार्क नतभागानां दिक्साम्यान्तरं मन्यथा दिग्भेदे अपक्रमः शेषस्तस्य जात्रिज्यया हता, परमापक्रमज्याप्ता चापं मेषादिगो रविः कर्काद्यौ प्रोज्य चक्रार्धात् तुलादौ भार्थ संयुतात् मृगादौ प्रोज्य भगणान् मध्याने अर्कस्फुटो भवित्। मध्याने कथम अर्कस्य संसाधनम् अस्माभिः कर्तुं शक्यते, कथं च सूर्य सिद्धान्ते प्रतिपादितं वर्तते, एतादृशाणां समेषां विषयाणां चर्चा अत्र प्रतिपादिता वर्तते। अत्र पश्यन्तु तावत् ग्रहलाघवे भुजमान संसाधनं सम्यक्तया तावत् अंकगणित मानेनैव प्रतिपादितं वर्तते। तत्र उक्तम् आचार्येण दोस्त्रिभुवनं त्रिभुर्ध्वं विशेष्यं रसैश्चक्रतोङ्काधिकं स्यात् भुजोनं त्रिभं कोटिरैकैककं त्रित्रिभै स्यात् पदं सुहृदमन्दोच्चमष्टाद्रयोंसा भवेत्। अत्र किं भवति तावत् राशित्रयात् पूर्णं जतकेन्द्रं ग्रहादिमानं वा सैव तत्र स एव मानं तत्तत् एव मानं अत्र भुजरूपेण परिनिष्ठितो भवति इति। एवमेव राशित्रयात् अधिकं यत् तदा राशिषड्भिः अन्तरितं कार्यं तदा भुजः भवति, यदि नवराशिभ्योऽधिकं चेत् तदा द्वादश राशिभ्यो विशोध्य यद् मानं भवति तदेव भुजमानं स्यात्। अस्माकं भास्कर प्रमुखैः तावत् सिद्धान्त शिरोमणौ प्रतिपादितं यत् मृदुचेन हीनो ग्रहो मंद केन्द्रम चलुच्चम ग्रहोनम भवेच्छिग्र केन्द्रम तुलाजादि केन्द्रे फलम स्वर्णमिव मृदुगेयमस्माद् विलोमम च शीघ्रम त्रित्रिभैर् पदम तानि चत्वारि चक्रे क्रमात् स्यात् युग्म युग्म संज्ञा च तेषाम् अयुग्मे पदे जात मिष्यन्त युग्मे भुजो बाहुहीनम त्रिभं कोटिरुक्ता। पश्यन्तु तावत् अत्र भास्करस्य तावत् वाक्ये श्लोके वा यादृशी सरलता प्राप्यते तावत् तादृशी अन्येषु श्लोकेषु न प्राप्यते। सामान्यरूपेण आचार्य भास्करेण भुजजनितवैशिष्ट्यं श्लोकेषु निबद्धं कृत्वा तावत् अस्माकं समक्षं समुपस्थापितमस्ति। तत्र किं भवति अर्थात् भुजोनं त्रिभं राशित्रयमेव पदसंज्ञम् अत्र विहितम्। एवमेव राशित्रयान्तर्गतराश्यादेः ज्यासाधन विषयत्वात् पदान्तर्गतराश्यादिर्ज्यासाधनं युक्तम्। एवं चक्रे द्वादश राशिषु पदानि चतुःसंख्यकानि तथा च राशित्रयान्तर्गते प्रथमपदे तथा षड्भान्तरिते द्वितीयं पदमिति, त्रिराश्यूनं राश्यादिकं कार्यं ततो नवान्तर्गते षडूनं, तृतीय पदांतर्गतम ततो द्वादशांतर्गते नवोन चतुर्पदांतर्गतम इति प्रतिपादितम अभिवर्तते। यथा सूर्य सिद्धांते पश्यन्तु ग्रहं संशोध्य मन्दोचात् तथा शीघ्रात् विशोध्य च शेषं केन्द्रं पदं तस्मात् भुजज्या कोटिरेव च गतात् भुजज्या विषमे गम्यात् कोटिः पदे भवेत्, युग्मे तु गम्यात् बाहुज्या कोटि जातु गतात् भवेत्। अत्र यदि अस्माभिः सैद्धान्तिकी प्रक्रिया अवलम्ब्य विचार्यते यत् गोलेषु अर्थात् सिद्धान्तस्य यद् मूलं वर्तते तद् वर्तते गोलम्,
बोलान भिज्ञो गुणकस्थ छात्र यथा भास्कर प्रतिपादितम अभी वर्तते तत्र किं भवति ग्रह स्थान गतम ध्रुव प्रोत वृत्तम नाड़ी वृत्त यत्र लगलम तत्र विश्वां सागर चिन्हम भवति तद बिंदु गोल संधियः जन नवत्यल्प मंतरम ते विश्वांसा इति उच्यन्ते एवमेव गोल संधि ग्रहांता ग्रह स्थानांतरम क्रांति वृत्ते क्षेत्रांसा भवन्ति ते च ग्रहभुजांसा अपिकथ्यन्ते एवमेव तत्र क्रांत्यांसा भुजः विश्वांसा कोटिः भुजांसा कर्णः इति चापजात्यं त्रिभुजं भवति इति यथोक्तम् अस्माकं गोल परिभाषायां यत पश्यन्तु स्थानो परिध्रुव प्रोतम नाड़िके नाड़िका मंडले युतम यत्र तद् विश्वांसाग्र चिन्हं विद्भेदुदाहृतं तच्चिह्न गोलसन्ध्योर्जत् खाङ्क भागल्पमन्तरं नाडिका मण्डले प्रोक्ता तैव विश्वांसकः गोलसन्धिग्रहस्थानं यावत् क्षेत्रांसकः स्मृतः क्रान्तवृत्ते च ते खेट भुजांसा अपि कीर्तितः क्रान्त्यंसका भुजो यत्र कोटिः विश्वांसकः तत्र क्षेत्रांसकः कर्णश्चाप्य जात्यमितीरितम् एवं तावत् अस्माकं परिभाषायां प्रतिपादितं वर्तते अयि भो मित्राणि ज्योतिषशास्त्रस्य गणितस्कन्धे एकं विशिष्टं महत्त्वमपि अस्माभिः परिलक्ष्यते किमिति सिद्धांत ज्योतिषस्य ज्ञानं गुरुर्विना गुरु ज्ञानं विना न निर्वहति कथमिति अत्र बहूनि पारिभाषिक पदानि सन्ति पारिभाषिक पदे पद ज्ञानं विना तावत् सिद्धांत जनित वैशिष्ट्य परिज्ञानं स्माभिः न कदापि कर्तुं शक्यते अतो अत्र पारिभाषिक पदानां संग्रहोपि कृतः वर्तते कथमिति यथा आयन बलनं पश्यन्तु तावत् आयन पदस्य को भी प्रायः बल संचलने तो भवति परंतु अयने न जातम अयनम परंतु अत्र सामान्यतया पदगत अर्थे नैव एतस्य संपूर्ति न भवितुं शक्नोति अतस्मादेव कारणात् आचार्यैः तावत् पारिभाषिक पदानां संग्रहोऽपि अत्र कृतम् एवं च भवतां समक्षम् एतस्य सन्दर्शनमपि कृतं यथा अयन पदेन किं भवति आक्ष पदेन किं भवति एवमेव स्पष्ट बलन पदेन याम्युत्तर व्रतस्य परिकल्पना कीदृशी वर्तते नाड़ी व्रतम किमिति क्रांति व्रतम किमिति अनेन प्रकारेण बहूनि व्रतानि बहूनां पारिभाषिक पदानां संग्रहोऽपि अत्र प्रतिपादितं वर्तते पश्यन्तु तावत् यदि आलेख चित्रम् अस्माभिः दृश्यते यत् व्रतचित्रं कथं वर्तते एवम् अत्र भवतां समक्षं तावत् मण्डलानां परिचर्चा अपि वर्तते यदि पाठस्य वृत्तचित्रं दृश्यते पश्यन्तु तावत् तस्मिन् पाठे किं किं महत्त्वपूर्णमिति येषां परिचर्चा अत्र अस्माभिः कर्तुं शक्यते भुजचापं कोटिचापं पश्यन्तु तावत् प्रथमे पदे एवं तृतीयपदे च ईव अर्थात् भुजचापं भवति नीच अपि भुजचापं भवति एवमेव द्वितीयपदे चतुर्थपदे च कनि भुजचापम् एवं च ऊज भुजचापम् अपि भवितुं शक्नोति यदि अस्माभिः विचार्यते यत् पाठस्यास्य मूलत्वं कथम् इति मूलपदेन अर्थात् यस्य विषयस्य परिचर्चा अस्माभिः अवश्यमेव करणीया भवति अस्माभिः कर्तुं शक्यते वा क्रियते च तत् किमिति तर्हि पश्यन्तु आचार्येण प्रतिपादितं वर्तते यत् सौम्य जाम्य अयनाक्षज तद बलनांसक सुसंस्कृतो यत स्पष्ट संज्ञ बलनम द्विविधम तत सोद्गमास्तद बसतो च जाज्या शेषो कोटि गुण संगुणिता ज्याप्ता त्रिज्यया च फलचाप लवाजे तद विहीन नख नवज्यका अप्ता त्रिज्यया च गुणिता सरदोर्जा तद धनु स्फुट सरह समसूत्रे चाक्षद्रिग्रह भुजेन सदास्य संस्कृतेर भवति बिंब भुजोत्र स्पष्ट एवहि कृतावपमत्स अपमहस एवमत्र यदि एतस्य व्याख्यानं क्रियते
श्लोकस्य व्याख्या वा क्रियते चेत् पश्यन्तु सौम्य जाम्य अयन आक्ष बसा, अर्थात उत्तरम अयनम द्विविधम तत्र भवति सौम्यायनम जाम्यायनम च, एवमेव तत्र बलनम अपि द्विविधम भवति आयन बलनम आक्ष बलनम। एतस्य चर्चा आचार्येण कृता दत्त आयन आक्षयोः बलनयोः संसकारेण एव सौ कथमिति कीदृशी तस्य जाति वर्तते तावत् जाम्य बलनम सौम्य बलनम वा, तद्वशात् स्पष्ट बलनम प्रतिपादितं वर्तते स्पष्ट बलनम द्विविधं तत्र कम सोद्गमः तद्वशतो अर्थात् सोदयः वशादेव स्पष्ट बलन ज्या भवति तत्र तैः प्रतिपादितं यत्र शेष कोणि शेष कोटि गुण संगुणिता अर्थात् सरकोटि गुण गुणिता त्रिज्यया च आप्ता ये फल आसवः भवन्ति ये चापांसा भवन्ति तैः यदि किं भवति अशीत्यधिक एक शत अंश परिमितैः विशोध्यन्ते अनया भक्त्या त्रिज्या च गुण्यते तस्य दौर्ज्या सर्वभुजज्या अथवा तस्य समसूत्रगत धनुः अर्थात चापात्मक मानम यद् भवति स तु स्पष्ट सरः भवति स्फुट सर माध्यमेन तावत् तस्य स्पष्ट बिंब भुजः साध्यते। यदि अस्य सरलार्थः क्रियते तर्हि पश्यन्तु उत्तर दक्षिणोत्पन्न अयन आक्ष बलनंच अनयोः वशात् स्पष्ट बलनस्य संसाधनम् आचार्येण प्रतिपादितं वर्तते तत् स्पष्ट बलनमपि सोदयासो वशात् देवद्विधं भवति स्पष्ट बलनस्य ज्या स्पष्ट बलनज्या सरकोटिज्या गुणिता त्रिज्यया च भक्ता तदा फलचापांसा भवन्ति यथा गणितात्मकं सूत्रं भवतां समक्षं दृश्यते त्रिज्यायां स्पष्ट बलनज्या प्राप्यते तदा सरकोटिज्यां किमिति तर फलचापांसा भवति। द्वितीयः यः अनुपातः भवतां समक्षं दृश्यते चेत् किं भवति यदि त्रिज्यायां किं भवति अशीत्यधिक शत अंश परिमितेन विशोधितं यत् फलचापांसः तर्हि एव प्राप्यते चेत् सर्वभुजज्यायां किम् इति स्फुटसरज्या भवति अर्थात् फलचापांसविहीन नखज्या सर्वभुजज्या गुणिता कार्या तदा त्रिज्यया भक्ता एवं स्पष्ट तावत् स्फुटसरज्या भवति इति। एवमत्र समसूत्रे तस्याः स्पष्टसरज्यायाः चापं स्पष्टसरो भवति अस्य स्फुटसरस्य आक्ष द्विग्रहभुजेन संसकारेण स्पष्टः बिम्बीयभुजः भवति। एवं प्रकारेण स्पष्टः बिम्बीयभुजमानं स्पष्ट अपमादिना संसाध्यते। एवं यदि अग्रे विचार्यते अस्माभिः तर्हि पश्यन्तु आक्ष दृग्रह भव स्फुट संज्ञा बलनांसक वियुं नवतिज्या जातयात्र बृहता त्रिगुणाग्नि इसुज्यया इसुज्यका स्फुटतरा सरदिग्भव दिग्भा। अत्रापि यदि व्याख्यानं भवतां समक्षं दृश्यते चेत् किं भवति अत्रापि त्रिज्यया गुण्यते आक्ष दृग्भव स्फुट बलनांसकः सरज्यया यत् निष्पद्यते तेन विभज्यते तरे स्फुटतर अस्फुटतरा अर्थात सरदिग्भवा स्पष्ट सरदिग्ज्ञानं भवति इति। यदि अस्य सरलार्थः क्रियते चेत् किं भवति आक्ष दृग्रहोत्पन्न स्पष्ट संज्ञवलनांसक रहित नवतंस्य जका यदि तया भक्ता सरज्यया त्रिज्यया गुणिता कार्या तदा सा स्पष्टा सरदिक् भवति इति। एवम् अनुपातोपि भवद्भिः दृश्यते यत् नवत्यंश विशोधनेन आक्ष दृग्रहो स्पष्ट संज्ञा बलनांसः परिमितेन यदि त्रिज्या प्राप्यते चेत् सरज्यायां किमिति स्पष्टा सरदिक् भवति। अयिभो मित्राणि उपपत्ति संसाधनं विना एतस्य मानं पूर्णतां न याति अतः यदि उपपत्तेः कथनं प्रवचनं वा क्रियते चेत् किं भवति सामासेन भवतां समक्षम् उपस्थाप्यते मया वस्तुतः बिम्बोत्पन्न त्रिज्यामिते बिम्बगत कदम प्रोत ध्रुवप्रोत वृत्तयो अंतर्गत चिच्चापमानं बिम्बीयायन बलनं तथा च बिम्बगत समप्रोत ध्रुवप्रोतयो अंतर्गत चिच्चापमानं तत्तु बिम्बीयाक्षबलनं भवति।
अनयोः संसकारेण तावत्तत् समप्रोत् कदम्बप्रोत् वृत्तान्तरगत चापमानं स्पष्ट बलनं भवति इति। एवमत्र यदि विचार्यते एक आलेखस्य परिचर्चा वा क्रियते तर्हि पश्यन्तु क्षेत्रं कीदृशं निर्मितं वर्तते। अत्र किं भवति प बिम लोपो अर्थात् क्षितिजवृतं भवति, तत्र बिम्पदेन तत्रस्थबिम्बं भवति, एवमेव पूपदेन पूर्वस्वस्तिकं, कपदेन कदम्बं, कि तत्र तेन कबिङ्ग्र इति पदेन बिम्बगत कदम्ब प्रोक्तवृत्तं भवति, तत्रैव च बिङ्ग्र पदेन मध्यं सरः, एवं च बिलग्र पदेन भवृत्तम् अर्थात् क्रान्तवृत्तस्य परिकल्पना कृता वर्तते। अत्र लपदेन लग्नम्, ततो नमत्यंशेन कृतं वृत्तम् अर्थात् प ख क ख वि अर्थात् दिक्षेप वृत्तं भवति। तत्र क वि ल त्रिभुजे जाज्या तस्य कोणमानं क ल बिं परिमितं भवति, तत्रानुपातः यदि क्रियते ज्या क ल परिमिते ज्या क वि लं प्राप्यते तदा ज्या क वि परिमितं किमिति। अत्र अनुपातः भवतां समक्षं तावत् दृश्यते यत् त्रिज्या परिमितेन एवं मानम् अशीत्यधिक एकशतविशोधनेन क वि ल परिमितं भवति तदा कोज्या सपरिमिते किमिति। अस्य अनेनैव द्वितीयोऽपि अनुपातः दृश्यते, अस्याः शापः कोट्यंशाः भवन्ति। एवं यदि अग्रे विचार्यते तदा पश्यन्तु अनुपातः कीदृशः प्रदर्शितः वर्तते। कोण बी लग्र परिमिते ततः बी लग्र त्रिभुजे यदि अनुपातः क्रियते तस्य चापं बी ल परिमितं कथम् आगच्छति, वस्तुतः समसूत्रे अर्थात् क्षितिजे स्पष्ट सरमानम् आगच्छति। आयन दिक्कर्मानयने ध्रुव प्रोते स्पष्ट सरः, आयन आक्ष दिक्कर्मानयने तु संप्रोत एव गेयः, वस्तुतः बिम्बगत ध्रुव प्रोत भवृत्त योगो यथा आयन दृग्रहस तथैव बिम्बगत समप्रोत भवृत संपात बिंदु आक्ष दृग्रहो भवत् अस्माभिः ज्ञातव्यः। तत्र किं भवति, तत्र लपदेन आक्ष दृग्रह, पूलपदेन तावत् आयन दृग्रह भुजः, अनेन संस्कृतः बिल स्पष्ट सरस्तु पूबिम्पदेन बिम्बियो सरो भवति। तत्र क्षेत्र प्रदर्शनं क्रियते, पश्यन्तु तावत् अयन प्रोतवृतं कथं निर्मितं, तावत् अयन एवमिव परमाक्रान्तिः तत्रैव नाडीक्रान्तवृत्तयोः परमान्तरं भवति, तावत् क्रान्तवृत्ते किं भवति भुजांशाः एवमिव नाडीवृत्ते विश्वांशाः भवन्ति। यदि ध्रुवप्रोतवृत्तं ग्रहगत स्थान कृतम् अस्माभिः निर्मीयते चेत् तस्य स्वरूपम् आलेखे यथा दृश्यते तथैव भवति इति। अत्र पश्यन्तु उपदेन उत्तरदिक्, दपदेन दक्षिणदिक्, कपदेन कदम्बस्थानम्, एवमेव ध्रुवपदेन ध्रुवस्थानम्, उ क ध्रुव प म द पदेन अयनप्रोतवृत्तं, म प पदेन परमाक्रान्तिः, एवमेव गो अ पदेन भुजांशः, एवं गो ई इति विश्वांशः, तथा च ओ ई पदेन क्रान्त्यांशः, स तु भुजपरिमितं प्राप्यते। वस्तुतः आलेख परिज्ञानेन अस्माभिः विषयस्य तावत् ज्ञानं सारल्येन कर्तुं शक्यते यत् कोऽयं विषयः कोऽयं विशेषः वा भवति, कथं भुजस्य संसाधनम् अस्माभिः कर्तुं शक्यते, एतत् सर्वम् अपि अत्र प्रतिपादितं वर्तते। अयि भो मित्राणि, यदि अस्माभिः विचार्यते यत् पाठस्यास्य सारांशिका कीदृशी वर्तते, कथम् अस्माभिः साररूपेण एतस्य ग्रहणं करणीयं, किं किं च अत्र प्रतिपादितं वर्तते यैः अस्माकं ज्ञाने ज्ञाने तावत् वृद्धिः भवति, ज्ञाने तावत् लाभकरो भवति, तर्हि यदि विचार्यते प्राथम्येन तत् भुजस्य संसाधनं भुजपदेन किमिति, तर्हि यदि रवि मे सादिराशित्रे गतो भवति तदा तस्य प्रथमपदे गतत्वात् गतचापतुल्यमेव भुजमानं भवति। एवमेव कर्क्यादौ द्वितीयपदत्वात् ऐस्य चापमेव भुजमिति। तत्र किं भवति, भारधात् शोधनेन भुजः ज्ञायते गणितक्रियायाम्। एवमेव तुलादौ तृतीयपदे गतचापमेव भुज, तत्र किं भवति, भार्धद्युक्तादेवं तस्य गणितादिकं मानं भवति। परञ्च यदि मकरादौ भवति
सायन रवि तरह किंभवति चतुर्थ पदे ऐस्य चापस्य भुजत्वात् तावत् जदमानम् आगच्छति तस्य भगणात् शोधितात् तावत् जदमानम् भवति तस्य रवे भुजो भवति इति। एवं यदि अत्र एवं अन्यः जः अन्यत् यद् विषय प्रवर्तनम् अत्र आचार्येण कृतं तद् वर्तते ग्रस्थानकं ध्रुवप्रोत वीर्ते नाड़ी वृत्ते यत्र लगति तद् विश्वांसाग्र चिह्नं भवति। विश्वांसाग्र चिह्न गोल संदयो यत् नवत्यल्पांतरं ते विश्वांसाः कथ्यन्ते। वस्तुतः गोल संधि ग्रस्थानांतरं क्रांति वृत्ते नवत्यल्प अंतरं क्षेत्रांशः ते च ग्रहभुजांशा अपि कथिताः। यदि चाप जातृत्रिभुजे एतस्य स्थिति अस्माभिः दृश्यते चेत् पश्यन्तु क्रांत्यांशाः अत्र किं भुजः भवति, विश्वांशाः किं भवति कोटिः भवति, क्षेत्रांशाश्च कर्णपदेन व्यपदिश्यते यस्य मानं भवतां समक्षं तावत् यस्य संरचनापि भवतां समक्षं दृश्यते। अक यद् भवति चतुर्भुजांशः, अयि क्रांत्यांशः तत्र, एवमेव ईक विश्वांशः अत्र क्षेत्रत्रयं निर्मितमस्ति भुज कोटि कर्णः। तद्वशात् जात्यत्रिभुजे बहूनां मानानां संसाधनम् अस्माभिः कर्तुं शक्यते। अत्र यदि बलनस्य चर्चा क्रियते यथा बलनं प्रतिपादितं वर्तते बल संचलने धातुत्वात् बलनस्य निष्पत्तिः भवति इति, अर्थात् बलनं नाम चलनं, तत्र द्विविधं बलनं भवति आक्षबलनम् अयन बलनं च। एवम् अक्षांशवशात् उत्पन्नं यद्बलनम् आक्षबलनम् एवं च अयनवशात् यदुत्पन्नं तत्तु अयन बलनं भवति। यथा यदि पारिभाषिक पदे एतस्य ज्ञानं क्रियते चेत् किं भवति ग्रहक्षितिजे ग्रहगत ध्रुवप्रोत कदम्बप्रोत वृत्तयो अंतरम तावत् किं भवति आक्षबलनम्। एवमेव नाड़ी क्रांत वृत्तयोर मध्ये यदंतरम ग्रहक्षितिजे तद् भवति आयन बलनम्। वस्तुतः ग्रहगत समप्रोत ध्रुवप्रोतयोर मध्ये तावत् ग्रहक्षितिजे यदंतरम समायाति तदेव पूर्वापर वृत नाड़ी वृत्तयोर मध्ये मध्ये यदंतरम तत्तुल्यमेव भवति तदेव तावत् किं भवति आक्षबलनम्। एवमत्र आयन अक्षयोः बलनयोः संसकारेण पूर्वापर वृतक्रांत वृत्तयोर मध्ये स्पष्ट बलनम् भवति। अत्र आक्षद्रिग्रह भुजेन स्फुट सरस्य संसकारेण स्पष्टः बिम्बीय भुजोऽपि भवति। अत्र बिम्बगत ध्रुवप्रोत क्रांत वृत्त योगो यथा तत्र आयन दीर्घः भवति। वस्तुतः मित्राणि विचारणीयोऽयं विषयः यत्र अस्मिन् स्थले तावत् आचार्य कमलिक कमलाकरेण बहूनां विषयाणां संग्रहोऽपि कृतं वर्तते एवं च अन्येषां मतानां खण्डनपूर्वकं गणितीय पद्धतौ सिद्धान्ते वा यद्वैशिष्ट्यं तैः लब्धम् सैद्धांतिक रीत्या यत्र कुत्रापि खंडनम मंडनम वा तैः दृष्टम अनुभूतम च तादृशानां समेषां स्थल विशेषाणां संग्रहोऽपि यत्र कृतमिति मन्ये। अत्र यदि विचार्यते मुख्य रूपेण तर्हि विषयत्रयस्य परिचर्चा मुख्य रूपेण आचार्येण तावत् कृता। प्रथमं किं भवति तावत् भुजपदेन किम् अवगम्यते भुजस्य संसाधनं वा अस्माभिः कथं कर्तुं शक्यते एवं च बलन पदेन किम् अवगम्यते बलनम् इति किमिति कथं बलनस्य संसाधनं कर्तुं शक्यते तथा च आयन अक्षयोः बलनवशात् द्वयोः बलनयोः वशात् तावत् स्फुट बलनस्य गणना कथं कर्तुं शक्यते एतत् सर्वमपि यत्र समासेन सैद्धान्तिक परम्परया आचार्येण अत्र प्रतिपादितं वर्तते येन अस्माभिः सम्यक्तया अवगमने तावत् सारल्यम् एवं च समासरूपेण सर्वमपि वैशिष्ट्यं प्राप्यते। अतस्मादेव कारणात् अस्माभिः आचार्यकमलाकरप्रतिपादितसिद्धान्ततत्त्वविवेकस्य अध्ययनम् अवश्यमेव करणीयम्। अत्रैव मया विरम्यते। जयतु भारतं, जयतु संस्कृतम्।